श्रीमन्नारायणीयं त्रिपञ्चाशन् दशकं धेनुकासुरवधवर्णनम्। अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम्। अतीत्य बाल्यं जगतां, बाल्यं जगतां because of sandhi, anuswara changes to new there. पते त्वम् उपेत्य पौगण्डवयः is a compound word, it becomes paugandavayo because of sandhi. Manojnam is a compound word. अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनम् is a compound word. उत्सवेन वत्सावनमुत्सवेन प्रावर्तथाः, the visarga is dropped because of sandhi and the second tha is mahapranaha. Goganapalanayam is a compound word. So upekshya vatsavanamutsaven pravartatha goganapalanayam. अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम्। उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव तीर्णः तदेव देवारभथास्तदायत्। उपक्रमस्य अनुगुणा, उपक्रमस्यानुगुणा because of sandhi एव, उपक्रमस्यानुगुणैव because of sandhi, सा इयं सेयं because of sandhi, मरुत्पुराधीश is a compound word, dhas mahapranah, तव प्रवृत्तिः उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः। गोत्रापरित्राणकृते is a compound word, अवतीर्णः, गोत्रापरित्राणकृते अवतीर्णः because of sandhi, tat, the t in the end changes to the because of sandhi, एव तदेव देव आरभथाः, भा and thar mahapranah, देवारभथाः because of sandhi, visarga changes to su there, tada देवारभथास्तदा because of sandhi, yat गोत्रापरित्राणकृतेवतीर्णः तदेव देवारभथास्तदा यत्। उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेवतीर्णः तदेव देवारभतास्तदा यत्। कदापि रामेण समौ अनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीदामनाम्नः स्वसखस्य वाचा मोदादगा धेनुककाननन्त्वम्। कदापि रामेण समं वनान्ते is a compound word, समौ वनान्ते because of sandhi, anuswara changes to the nasal of va. Vanashriyam is a compound word, वीक्ष्य, vanashriyam वीक्ष्य because of sandhi, anuswara changes to the nasal of va. Charan सुखेन खा महाप्रणः, कदापि रामेण समौ वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन। श्रीदामनाम्नः is a compound word, visarga changes to su there, स्वसखस्य is a compound word, khas mahapranah, श्रीदामनाम्नः स्वसखस्य because of sandhi, vacha modat t changes to the because of sandhi, agaha modadagaha because of sandhi, visarga is dropped because of sandhi, धेनुककाननम् is a compound word, dha mahapranah, tvam, धेनुककाननं त्वं because of sandhi, anuswara changes to n there. श्रीदामनाम्नस्वसखस्य वाचा मोदादगा धेनुककाननन्त्वम्। कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीदामनाम्नस्वसखस्य वाचा मोदादगाधेनुककाननन्त्वम्।